श्रीगुरुभ्यो नमः। कर्तृधिकरणम् कर्ता शास्त्रार्थवत्वात्। अत्र आत्मनः कर्तृत्वम् इति कश्चित् स्वभावः निरूप्यते। परिमाणं निरूपितं पूर्वाधिकरणे। इदानीं कर्तृत्वं निरूप्यते कस्य? जीवात्मनः। सर्वोपि जीवात्मसम्बन्धी विचारः। कर्तृत्वं किमर्थं निरूप्यते इत्युक्ते इदमपि साङ्ख्यमतखण्डनाय। साङ्ख्यमते तु बुद्धिः कर्त्री, पुरुषस्तु पुष्करपलाशवन्निर्लेपः इति पठ्यते। तर्हि पुरुषस्य इत्युक्ते आत्मनः कर्तृत्वं सर्वथा नास्ति इति तेषां मतं। तस्य निराकरणं कृत्वा आत्मनः कर्तृत्वं निरूपणीयम् इति इदम् अधिकरणं प्रवर्तते। तर्हि वेदान्तसिद्धान्ते आत्मनः निर्धर्मकत्वं खलु स्वीकृतम् इति विचार्यमाणे तत् सत्यं। यदिदं कर्तृत्वम् अस्मिन् अधिकरणे निरूप्यते तच्च पारमार्थिकम् इति तु न, किन्तु व्यावहारिकमेव इति अग्रिमेण अधिकरणेन निरूप्यते। यथा च तक्षोभयथा इति एकम् अधिकरणम् अग्रे वर्तते। एवञ्च एतद् अधिकरणद्वयं मिलित्वा सिद्धान्तस्य निर्णयं करोति इत्येव। एवञ्च प्रथमतः कर्तृत्वम् आत्मनः वक्तव्यमेव इति समर्थ्य अनन्तरं तत् कर्तृत्वं स्वाभाविकं न, तस्य स्वरूपान्तर्गतं न, किन्तु औपाधिकमेव इति समर्थनाय अग्रिमम् अधिकरणं भविष्यति। साङ्ख्यमते तु कर्तृत्वमेव नास्ति, सर्वथा नास्ति इति वर्तते। तत् खण्डनपूर्वकम् अत्र आत्मनः कर्तृत्वम् अस्ति इति प्रथमतः समर्थ्यते। तत्र अस्ति इति समर्थनाय इदम् अधिकरणं कर्तृधिकरणम् इति उच्यते। तद्गुणसारत्वाधिकारेणैव अपरोपि जीवधर्मः प्रपञ्च्यते इति। तद्गुणसारत्वाधिकारेण, तद्गुणसारत्वाधिकारो नाम बुद्धेर्धर्मानादायैव आत्मनः परिमाणम् इत्यादिकं निरूपणीयम् इत्युक्तम्। आत्मनः परिच्छिन्नत्वानुभवः बुद्धेः परिच्छिन्नत्वादेव। तर्हि बुद्धिधर्माः अनेके आत्मनि भासन्ते इत्यस्ति। तत्सम्बन्धे तत् विचारप्रसङ्गे इदमपि एकं विचार्यते। किं? कर्तृत्वविषये। कर्तृत्वम् इति कश्चन जीवधर्मः, सोऽपि एकः बुद्धिसम्बन्धात् भासते इति। तदस्ति वा इत्युक्ते अस्ति इति वक्तव्यम्। आरोपितं तु अस्ति एव, व्यावहारिकं। बुद्धिसम्बन्धात् भासते इत्युक्ते नास्ति इति किल आयाति इति तु पश्चात् विचारणीयं। तत्र नास्ति इति कथनस्य कः आशयः, अस्ति इति कथनस्य कः आशयः इति एतद्द्वयमपि स्पष्टीकर्तव्यं। साङ्ख्यमतापेक्षया किं वैलक्षण्यम् अन्ततो गत्वा निरूपितम् इत्यपि समर्थनीयं। सर्वम् इदं पठित्वा अग्रिमाधिकरणं च पठित्वा निरूपयिष्यामः। इदानीं यथाश्रुतं भाष्यं पठ्यते, विचार्यते। तद्गुणसारत्वाधिकारेणैव अपरोपि जीवधर्मः प्रपञ्च्यते, कर्ता चायं जीवः स्यात्, कस्मात्? शास्त्रार्थवत्वात्। शास्त्रार्थवत्वाय इत्यर्थः। शास्त्रस्य इत्युक्ते कर्मविधायकस्य शास्त्रस्य। यजेत स्वर्गकामः इत्यादि शास्त्रस्य अर्थवत्वाय आत्मनः कर्तृत्वम् अङ्गीकर्तव्यम् इति युक्तिः। कर्मविधायकशास्त्रस्य अर्थवत्वम् अन्यथा न स्यात्। यतोहि कर्मविधायकं शास्त्रं ब्राह्मणो यजेत इत्यादिना कस्य यागकर्तृत्वं बोधयति, केन यागः कर्तव्यः इति पृष्टे शरीरेण इति वा, शरीरस्य यागकर्तृत्वम् इति वा, अथवा अंतःकरणस्य कर्तृत्वम् इति वा, आत्मनः कर्तृत्वम् इति वा, का विवक्षा श्रुतेः इत्युक्ते आत्मनः कर्तृत्वम् इत्येव विवक्षा।
न तु अन्तःकरणस्य कर्तृत्वम् इति। आत्मनः कर्तृत्वं विवक्षित्वा एव श्रुतिः कर्माणि विधत्ते इत्यवश्यं वक्तव्यं। तेषां वाक्यानां प्रामाण्यं रक्षणीयं चेत् आत्मनः कर्तृत्वं वक्तव्यं। तावानेव इदानीम् अर्थः। तस्य तात्पर्यं पश्चात् पर्यालोचयामः। तत्र बहु पर्यालोचनीयं किमपि नास्ति। आत्मनः कर्तृत्वं सर्वथा नास्ति इति साङ्ख्येन उक्तं, तदसङ्गतम् इत्येव। सर्वथा नास्ति आत्मनः कर्तृत्वं शशशृङ्गतुल्यं सर्वथा नास्त्येव इत्युक्तं साङ्ख्येन, तथा न वक्तव्यम्। आत्मनि कर्तृत्वम् अस्ति, तच्च आध्यासिकम् इति तु अन्यदेतत्। आध्यासिकं वा कर्तृत्वम् आत्मनि वक्तव्यमेव इति निरूप्यते। तत्र आध्यासिकत्वांशः अस्य अधिकरणस्य विषयो न। अस्य अधिकरणस्य विषयस्तु कर्तृत्वम् अस्ति इति तावदेव। तच्च आध्यासिकमिति अग्रिम अधिकरणस्य विषयः। एवं विषयविभागः ज्ञातव्यः। कर्ता चायं जीवः स्यात् कस्मात् शास्त्रार्थवत्वात् एवञ्च यजेत जुहुयात् दद्यात् इत्येवं विधं विधिशास्त्रम् अर्थवत् भवति। अन्यथा तदनर्थकं स्यात् तद्धि कर्तुः सतः कर्तव्यविशेषमुपदिशति। कर्तुः सतः कर्तव्यविशेषमुपदिशति इत्युक्ते कर्तृत्वेन प्रतीतिरेव यदा नास्ति, कर्तृत्वञ्च नास्ति, तस्यां दशायां कर्तृत्वविशेषः बोधयितुं शक्यते वा? कर्तव्यविशेषं बोधयितुं शक्नोति वा? यः आत्मानं कर्तारमेव न मन्यते तं प्रति किमपि विधिशास्त्रं न प्रवर्तते इत्येव सिद्धान्तः। इत्येव वक्तव्यं। जीवन्मुक्तान् प्रति विधिनिषेधशास्त्रं न प्रवर्तते इति। अस्मान् प्रति प्रवर्तते इत्युक्ते किं कारणम् इत्युक्ते अस्माकं कर्तृत्वप्रतीतिरस्ति, कर्तृत्वाभिमानो वर्तते। तादृश अभिमानविषयीभूतं कर्तृत्वञ्च वर्तते। तद् व्यावहारिकमित्यन्यते। तत् व्यावहारिकमस्ति किल, तदेव व्यावहारिकं कर्तृत्वं स्वभावसिद्धं नाम कोऽर्थः? अनादिसिद्धम् इति। स्वभावो न इति अग्रे वक्ष्यते, तथापि स्वभावसिद्धं मयि इति मया उक्तम् अनादि इत्यभिप्रायेण। अनादि किं प्रवाहतः अनादित्वं वक्तव्यम्। अस्य अध्यासस्य स्वरूपेण अनादित्वं न वक्तव्यं। सुषुप्तिकाले तिरोधानं वर्तते कर्तृत्वस्य, प्रलयकाले तिरोधानं वर्तते, पुनरुत्पत्तिरस्ति, परन्तु प्रवाहतः अनादिः वर्तते। अनादि वर्तते इदं कर्तृत्वं। तच्च बुद्ध्युपाधिसम्बन्धादिति यद्यपि सिद्धान्तो वर्तते, अथापि अस्ति कर्तृत्वं, व्यावहारिकमस्ति। इदं च व्यावहारिकम् आत्मनः कर्तृत्वम् आदायैव शास्त्रं प्रवर्तते इति अवश्यं वक्तव्यम्। किमर्थं तथा वक्तव्यम् इत्युक्ते अन्यथा भ्रान्तिसिद्धं कर्तृत्वमादाय इति पर्याप्तं न। भ्रान्तिसिद्धमपि व्यावहारिकमिति वक्तव्यं। कर्तृत्वभ्रान्तिः भ्रान्तिर्भवतु, व्यावहारिकी भ्रान्तिः, व्यावहारिकविषयकभ्रान्तिः, न तु प्रातिभासिकभ्रान्तिः। कुत इत्युक्ते अन्यथा शास्त्रेण कृता वर्णादिव्यवस्था, वर्णाश्रमादिव्यवस्था अनुपपन्ना स्यात्। यतोहि यस्य कस्यापि अहं ब्राह्मण इति भ्रमो भवति। भ्रान्तिसिद्धं कर्तृत्वमादाय शास्त्रं प्रवर्तते चेत् ब्राह्मणत्वभ्रमवतः अन्यस्यापि शास्त्रेण प्रवृत्तिः प्रामाणिकी स्यात्, शास्त्रं तस्यापि प्रवर्तकं स्यात्। कर्तृत्वभ्रमस्तु शास्त्रोक्त विशेषाः यस्य यादृशं कर्तृत्वं मया किं प्राप्तव्यमस्ति, तत्र ये धर्माः ते सर्वे तत्र प्रातिभासिका एव यथा कथञ्चित् भ्रान्तिसिद्धाः धर्माः पर्याप्ताः इति न मन्तव्यम् इति। तत्र शास्त्रीयस्य अधिकारस्य प्राप्त्यर्थम् आत्मनः ये धर्माः शास्त्रेण निर्दिष्टाः वर्तन्ते, ते धर्माः व्यावहारिकाः अपेक्ष्यन्ते, न तु यथा कथञ्चित् भ्रमसिद्धाः। अतः प्रातिभासिकं ब्राह्मण्यमादाय शास्त्रं प्रवर्तकं न भवति, व्यावहारिकं ब्राह्मण्यमादाय इति वक्तव्यं। तद्वदेव कर्तृत्वविषयेपि तथैव व्यावहारिकमेव कर्तृत्वमादाय शास्त्रं प्रवर्तकम् इति वक्तव्यम्।
अन्यथा शास्त्रोक्तव्यवस्था न स्यात्। अतः तदपि साङ्ख्यो नाङ्गीकरोति इति विशेषः। साङ्ख्यस्तु इदमपि नाङ्गीकरोति इति स्थिते सः खण्डनीयः। एतदर्थम् इदम् अधिकरणं प्रवृत्तम्। कर्तृत्वम् इत्युक्तौ कृत्याश्रयत्वम् इत्यर्थः। कृतिस्तावत् अन्तःकरणस्य भवति, अन्तःकरणपरिणामः। वस्तुगत्या अन्तःकरणे एव कृतिः वर्तते, किन्तु तद्वत्त्वं सम्बन्धः आत्मनि अध्यस्यते अनिर्वचनीयः। एवं सम्यक् तथैव कर्तृत्वं नाम कर्तृत्वम् इत्यस्मिन् पदार्थे कृतिः इति प्रविष्टा। कृतिमत्वं कर्तृत्वं, सा च कृतिः भवदुक्तरीत्या अन्तःकरणस्य परिणामः। तर्हि अन्तःकरणे अन्तःकरणगतमेव कर्तृत्वम् आत्मन्यारोप्यते इति अस्माकं ग्रन्थेषु व्यवहारो दृश्यते। अन्तःकरणगतमेव कर्तृत्वम् अस्य अर्थः कः इत्युक्ते अन्तःकरणे कर्तृत्वं वर्तते न वर्तते इति न, परन्तु अन्तःकरणगतं कर्तृत्वमादाय कर्ता इति शास्त्रेण नोच्यते इति विशेषः। अयं सूक्ष्मांशः। अन्तःकरणे कृत्याकारेण यः परिणामः सः कस्य परिणामः? अन्तःकरणस्यैव परिणामः। कृतिस्तु अन्तःकरणस्य परिणामः एव नास्ति इति न। तर्हि परिणामपरिणामिभावसम्बन्धेन कृतिः कुत्र अस्ति? अन्तःकरणे एव वर्तते, न तु आत्मनि। परन्तु शास्त्रेण यजेत इत्यादि शास्त्रेण निर्दिश्यमानं कर्तृत्वं कस्य कर्तृत्वम् इति पृष्टे उपादेयभावसम्बन्धेन इत्युक्ते परिणामपरिणामिभावसम्बन्धेन अन्तःकरणे विद्यमानं कर्तृत्वमादाय शास्त्रं न प्रवर्तते। किन्तु अन्तःकरणे केनचित् सम्बन्धेन विद्यमाना या कृतिः सा आत्मनि आध्यासिकसम्बन्धेन आरोप्यते इति वक्तव्यम्। इमं च आरोपम् आदाय शास्त्रं प्रवर्तयति यजेत इत्येवम्। अन्तःकरणस्य च कृतेश्च सम्बन्धः समसत्ताकसम्बन्धः, समसत्ताकत्वं वर्तते। समसत्ताकपदार्थः कृतिः। तर्हि समसत्ताकतादात्म्येन कृतिः अन्तःकरणे वर्तते। अन्तःकरणे कृतिरध्यस्ता इति वयं न वदामः, अन्तःकरणस्य परिणामः सः। तर्हि अन्तःकरणस्य कृतेश्च यत् तादात्म्यम् उपादान उपादेयभावकृतं तादात्म्यं खलु, परिणाम्योपादान उपादेयभावकृतं तादात्म्यं कृतेः अन्तःकरणस्य च वर्तते। इदं च तादात्म्यं व्यावहारिकं तादात्म्यं समसत्ताकं तादात्म्यम्। एवञ्च अन्तःकरणे कृतिः केन सम्बन्धेन अस्ति इत्युक्ते तादात्म्यसम्बन्धेनैव। तच्च तादात्म्यं कीदृशम् इत्युक्ते व्यावहारिकमेव, प्रातिभासिकं न। अन्तःकरणे कृतेश्च सम्बन्धः व्यावहारिक एव, परन्तु अन्तःकरणस्य कृतेः यः व्यावहारिकः तादात्म्यसम्बन्धः तम् आदाय शास्त्रं न प्रवर्तते। किन्तु तस्याः एव कृतेः व्यावहारिकेणैव तादात्म्येन आत्मनि यः आरोपः तम् आरोपं पुरस्कृत्य शास्त्रं प्रवर्तते इति अत्र सूक्ष्माभिप्रायः। तदादाय शास्त्रं प्रवर्तते। तर्हि शास्त्रम् आत्मनः कर्तृत्वं स्वीकृत्य अनूद्य अङ्गीकृत्य प्रवर्तते, न तु कर्तृत्वं विधत्ते। तर्हि श्रुतिविरोधो भवति। आत्मा कर्ता इति विधत्ते इति नास्ति, एवं श्रुतिर्नास्ति। परन्तु आत्मनः कर्तृत्वं लोकसिद्धमेव अनूद्य। कीदृशं तद् लोकसिद्धम् इत्युक्ते अन्तःकरणरूप उपाधिसम्बन्धबलात् आत्मनि आरोप्यमाणम् इति। तदपि व्यावहारिकमेव। तर्हि सम्बन्धमात्रम् आरोपितम् इति न वक्तव्यं वा? कृतिरपि आरोपिता? कृतिः सम्बन्धमात्रम् आरोपितं पर्याप्तं। सम्बन्धमात्रम् आरोपितं, सम्बन्धमात्रम् आरोपितम् इत्येव। आरोपितत्वं सम्बन्धे एव। यतः कृतिः तत्र अन्तःकरणे अस्ति किल, अनिर्वचनीयकृतिः अन्या नोत्पत्तव्या। सत्यं, यतः स्वरूपपदार्थोत्पत्तिर्नापेक्षते, अन्यथाख्यातिरेव तत्र। आरोप्य सन्निकर्षस्थले अन्यथाख्यातेरेव अभ्युपगमादित्युच्यते खलु। तर्हि सम्बन्धमात्रम् अनिर्वचनीयम् आरोप्यते। तथा च अनिर्वचनीयेन सम्बन्धेन कृतिः आत्मनि आरोप्यते इति।
तर्हि सम्बन्धः नाम सः सम्बन्धः प्रातिभासिकः वा न व्यावहारिक एव अनिर्वचनीयसम्बन्धः इत्यस्य तदेव वदन्नस्मि इदानीं तदेव वक्तुम् आरब्धम् अनिर्वचनीयसम्बन्धः इति कथनस्य तात्पर्यं किम् इत्युक्ते समसत्ताकत्वं नास्ति इति आत्मनि यदा आरोप्यते तदा आत्मनः पारमार्थिकसत्ता आत्मनि आरोप्यमाणस्य सम्बन्धस्य तु व्यावहारिकसत्ता अन्तःकरणे तु यदा इदं कर्तृत्वं तिष्ठति तदानीं समसत्ताकत्वं वर्तते अन्तःकरणेन सह अन्तःकरणमपि व्यावहारिकं तत्रत्य परिणामोऽपि कृत्यात्मकपरिणामोऽपि व्यावहारिकः अवगतं खलु तदेव एवं तदेव विषमसत्ताकसम्बन्धेन आत्मनि आरोप्यमाणा कृतिः आत्मनः कर्तृत्वव्यवहारप्रयोजिका इति वक्तव्यम् अन्तःकरणे तु समसत्ताकसम्बन्धेन विद्यमाना एव सा कृतिः अन्तःकरणपरिणामात्मिका विषमसत्ताकसम्बन्धेन आत्मन्य आरोप्यते एवञ्च सम्बन्धस्तु व्यावहारिकतादात्म्यमेव अन्तःकरणस्य कृतेश्च सम्बन्धः व्यावहारिकतादात्म्यम् आत्मन्यपि कृतेः सम्बन्धः व्यावहारिकतादात्म्यमेव तत्तु प्रातिभासिकं न पर्याप्तं प्रातिभासिकसम्बन्धेन आरोप्यते इति तु पर्याप्तं न व्यावहारिकसम्बन्धेन आरोप्यते इत्येव अपेक्ष्यते इति इदानीं निरूप्यते तत्र पुनः मया उच्यते अत्र एतत् सर्वम् अस्य अधिकरणस्य विषयो न अग्रिमाधिकरणेन निर्णेष्यमाणं विषयञ्च मनसि निधाय मया उक्तं तावदेव अस्मिन् अधिकरणे तु कर्तृत्वम् अस्ति तावदेव निरूप्यते अग्रे पश्यामः कर्ता चायं जीवः स्यात् कस्मात् शास्त्रार्थवत्वात् एवञ्च यजेता जुहुयात् दद्यात् इत्येवं विधं विधिशास्त्रम् अर्थवत् भवति अन्यथा तदनर्थकं स्यात् तद्धि कर्तुः सतः कर्तव्यविशेषम् उपदिशति कर्तुः सतः कर्तव्यविशेषम् उपदिशति कर्ता इति यः मन्यते तं प्रति प्रवर्तमानम् इदं शास्त्रं तव कर्तव्यविशेषः कः इति बोधयति न च असति कर्तृत्वे तत् उपपद्येत इति अत्र भाष्यकारैः कर्तव्यविशेषम् उपदिशति इति किमर्थम् उक्तम् इत्युक्ते अस्य पङ्क्तेः तात्पर्यं स्वारस्यं किमिति चेत् कर्तृत्वं न उपदिशति इति कर्तृत्वं न उपदिशति शास्त्रम् अतः सावधानतया लिखितं तैः कर्तव्यविशेषम् उपदिशति कर्तुः सतः कर्तृत्वं तु तस्य स्वयमेव अध्यासवशात् प्राप्तं तं प्रति कर्तव्यविशेषोपदेशे एव शास्त्रस्य तात्पर्यं न तु कर्तृत्वस्य उपदेशे इति विवक्षया तथा लिखितं न च असति कर्तृत्वे तदुपपद्येत कर्तृत्वमेव नास्ति इत्युच्यते चेत् सर्वथा शशविषाणतुल्यम् आत्मनः कर्तृत्वम् इति यदि उच्यते प्रातिभासिकम् इत्युच्यते चेदपि एतन्नोपपद्येत तथा इदमपि शास्त्रम् अर्थवत् भवति एषा हि द्रष्टा श्रोता मन्ता बोद्धा कर्ता विज्ञानात्मा पुरुषः इति एतादृशेष्वपि शास्त्रेषु कर्तृत्वम् आत्मनः उच्यते एष हि द्रष्टा एषः पुरुषः आत्मा द्रष्टा श्रोता मन्ता बोद्धा कर्ता विज्ञानात्मा पुरुषः इत्यादि श्रुतिरपि आत्मनः एव कर्तृत्वं वदति उपदिशति इति नोक्तव्यम् अनुवदति एवञ्च तादृश अनुवादान्यथानुपपत्तिरेव इदानीं प्रमाणत्वेन उपन्यस्यते विहारोपदेशात् अत्र अवतारिका वक्तव्या इदानीं यत् कर्तृत्वम् उक्तं तद् आत्मनः मास्तु शरीरस्य वा अन्तःकरणस्य वा भवतु तेन को दोषः शरीरस्य भवतु इति प्रथमतः पृच्छामः शास्त्रस्य प्रवृत्त्यन्यथानुपत्या कस्यचित् कर्तृत्वम् अपेक्षते इत्येव खलु तद् आत्मनः एव अपेक्षते इति किमर्थं शरीरस्य भवतु तत् इति शङ्कायां तस्य समाधानाय इदं सूत्रं प्रवृत्तं विहारोपदेशात् इति विहारो नाम सञ्चारः इतश्च जीवस्य कर्तृत्वं यत् जीवप्रक्रियायां सन्ध्ये स्थाने विहारमुपदिशति स्वप्नस्थाने सन्ध्यं स्थानं नाम स्वप्नः स्वप्नदशायां जीवस्य विहारम् उपदिशति स ईयते अमृतः यत्र कामम् इति स्वे शरीरे यथा कामं परिवर्तते इति च
तत्र स्वप्नद्रष्टा यः जीवः स तु अतीव स्वतन्त्रः तस्य विहारः श्रुत्या उच्यते लोकानुभवसिद्धश्च यत्र कुत्रापि सः स्वप्नदशायां विहरति इति वर्तते अयं च अनुभवसिद्धो विषयः श्रुत्या च अनूद्यते शरीरस्य अन्तश्च विहारः वर्तते बहिश्च विहारो वर्तते तर्हि स्वाप्निकस्य अस्य विहारस्य कर्ता कः इति वक्तव्यं जीव एव अन्यः कः भवितुमर्हति शरीरम् इति वक्तुं न शक्यते यतोहि शरीरस्य तत्र शय्यायां स्थितस्य अन्यत्र विहारो न सम्भवति तस्मात् स्वप्नदशाम् आदाय अपि जीवस्यैव कर्तृत्वं वक्तव्यम् आत्मन्येव अध्यारोपितं कर्तृत्वम् आदाय इदं अस्माभिरनुभूयते श्रुत्या च अनूद्यते इति वक्तव्यं तस्मात् आत्मनः एव कर्तृत्वं वक्तव्यं न तु अन्यस्य उपादानात् इतश्च अस्य कर्तृत्वं यत् जीवप्रक्रियायामेव करणानाम् उपादानं संकीर्तयति तदेषां प्राणानां विज्ञानेन विज्ञानमादाय इति प्राणान् गृहीत्वा इति च पश्यन्तु उपादानात् उपादानं नाम उपादानकारणमिति न उपादाय स्वीकृत्य स्वीकारदर्शनात् इत्यर्थः जीवप्रक्रियायां जीवप्रकरणे करणानाम् उपादानं संकीर्तयति करणानि उपादत्ते जीवः इति वदति इत्यर्थः जीवः किं करोति करणानि उपादत्ते ज्ञानकरणानि कर्मकरणानि च कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि च उपादाय जीवः जानाति करोति तदेषां प्राणानां विज्ञानेन विज्ञानमादाय इति प्राणान् गृहीत्वा इति च तर्हि अनेन किं ज्ञायते करणानाम् उपादानं यः करोति सः कर्ता इति अपेक्षते विज्ञानेन विज्ञानमादाय विज्ञानेन तृतीयान्तं तत्र कर्तरि तृतीया विज्ञानेन अत्र जीवपरः शब्दः विज्ञानमादाय बुद्ध्यादिकमादाय इत्यर्थः बुद्ध्यादीन् करणान् आदाय करणानि आदाय प्राणान् गृहीत्वा जीवः प्राणान् गृहीत्वा इति वर्तते कः गृह्णाति इति अपेक्षायां तस्य ग्रहणस्य कर्ता कश्चन अपेक्षते स तु प्राणादीनां कर्तृत्वं वक्तुं न शक्यते इति कृत्वा तदपेक्षया अन्यः सिद्ध्यति स च जीवः इति जीवस्यैव कर्तृत्वम् इति वक्तव्यम् इति व्यपदेशाच्च क्रियायां न चेन्निर्देशविपर्ययः इतश्च जीवस्य कर्तृत्वं यदस्य लौकिकेषु वैदिकेषु च क्रियासु लौकिकेषु च क्रियासु कर्तृत्वं व्यपदिशति शास्त्रं विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च इति पश्यन्तु पूर्वोक्तवदेव लौकिकेषु वैदिकेषु च क्रियासु कर्तृत्वं व्यपदिशति शास्त्रं व्यपदिशति अनुवदति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानम् इत्यस्ति अत्र विज्ञानशब्दः विज्ञातृपरः अंतःकरणमित्यर्थो न बुद्धिरित्यर्थोऽपि न इन्द्रियमित्यर्थोऽपि न किन्तु अत्र विज्ञानशब्दः जीवपरः विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च इत्यनेन विज्ञानशब्दवाच्यस्य जीवस्य यज्ञकर्तृत्वं कर्मकर्तृत्वं यज्ञः इति वैदिकं कर्म इति लौकिकम् इति वैदिकेषु लौकिकेषु च क्रियासु जीवस्य कर्तृत्वं व्यपदिशति श्रुतिः इति तदा शङ्का क्रियते ननु विज्ञानशब्दः बुद्धौ समधिगतः कथम् अनेन जीवस्य कर्तृत्वम् उच्यते इति विज्ञानमिति खलु शब्दः अस्ति तत् बुद्धिरित्यर्थेपि व्याख्यातुं शक्यते यद्यपि विज्ञानशब्दः उभयत्रापि दृष्टः तथापि बुद्धौ अपि योजयितुं शक्यते विज्ञानशब्दः बुद्धौ समधिगतः बुद्धावपि समधिगतः कथम् अनेन जीवस्य कर्तृत्वम् उच्यते अनेन वाक्येन जीवस्यैव कर्तृत्वम् उच्यते इति कथं निर्णेतुं शक्यते इति शङ्का तत्र उच्यते नेत्युच्यते जीवस्यैव एष निर्देशः न बुद्धेः अयं निर्देशस्तु जीवस्यैव निर्देशः न तु बुद्धेः निर्देशः न चेत् जीवस्य स्यात् निर्देशविपर्ययः स्यात् न चेत् जीवस्य स्यात् निर्देशविपर्ययः स्यात् न
तत्र सूत्रव्याख्यानं व्यपदेशाच्च क्रियायां न चेत् निर्देशविपर्ययः न चेत् एवं नास्ति चेत् निर्देशविपर्ययः स्यात्। विज्ञानेन इत्येवं निरदेक्ष्यत् इत्यर्थः। विज्ञानं यज्ञं तनुते इति न वदेत् श्रुतिः, किन्तु विज्ञानेन यज्ञं तनुते इति वदेत्। विज्ञानेन इत्येवं निरदेक्ष्यत्। तथा हि इत्युक्ते बुद्धिः यदि अत्र विवक्षिता स्यात् विज्ञानशब्देन तर्हि पूर्वस्यां श्रुतौ यथा तद्वत् अत्र अहं चिन्तयामि पूर्वस्यामपि श्रुतौ विज्ञानेन इति तृतीयान्तं पदं बुद्धिपरमेव भवितुमर्हति। प्राणानां विज्ञानेन विज्ञानमादाय, येषां प्राणानां रत्नप्रभा अस्ति वा? रत्नप्रभा अस्ति चेत् तत्र व्याख्यानं पश्यतु, अनन्तरं निर्णयं करोतु। मया पुस्तकं पुरतः न स्थापितं। विज्ञानेन इति बुद्धिपरतया एव गृहीतम् इति चिन्तयामि। यथा करणं विवक्ष्यते इति, करणविवक्षायां तृतीया वक्तव्या, करणतृतीया वक्तव्या। अत्र तु अस्यां श्रुतौ किम् अस्ति? प्रथमान्तं पदं विज्ञानं यज्ञं तनुते इत्यस्ति। तर्हि अत्र बुद्धिर्न विवक्षिता इति ज्ञायते। यदि बुद्धिर्विवक्षिता स्यात् तर्हि विज्ञानेन इति निरदेक्ष्यत्, यतोहि तस्याः करणत्वं तस्याः प्रसिद्धं। तथा हि अन्यत्र बुद्धिविवक्षायां विज्ञानशब्दस्य करणविभक्तिनिर्देशो दृश्यते, तदेषां प्राणानां विज्ञानेन विज्ञानमादाय इति। इदानीं स्पष्टं जातम्। इदमेव मया सन्देहपूर्वकम् उक्तम्। अत्रैव उदाहृता श्रुतिरेव भाष्यकारैः स्वयं व्याख्याता। तथा हि अन्यत्र बुद्धिविवक्षायाम्, अन्यत्र श्रुतौ बुद्धेर्विवक्षायां विज्ञानशब्दस्य करणविभक्तिनिर्देशो दृश्यते। इदमेव प्राणानां विज्ञानेन इति करणविभक्तिनिर्देशः दृश्यते, तदेषां प्राणानां विज्ञानेन विज्ञानमादाय इति। इह तु विज्ञानं यज्ञं तनुते इति कर्तृसामानाधिकरण्यनिर्देशात् विज्ञानं यज्ञं तनुते इति कर्तृसामानाधिकरण्येन विज्ञानपदं प्रथमान्तं प्रयुज्यते इति कर्तृसामानाधिकरण्यनिर्देशात्। कर्तृसामानाधिकरण्यं कथमित्युक्ते आख्यातेन कर्ता लक्ष्यते, लक्षितेन कर्त्रा सामानाधिकरण्यं भवति। सामानाधिकरण्यं भवति शब्दयोः, आख्यातस्य विज्ञानशब्दस्य च सामानाधिकरण्यम्। आख्यातस्य तु कर्तृर्थकत्वं लक्षणया, विज्ञानशब्दस्यापि अत्र लक्षणया विज्ञातृपरत्वं, विज्ञातृपरत्वम्। एवञ्च विज्ञानं विज्ञाता, विज्ञाता इत्यर्थः। अत्र विज्ञानं यज्ञं तनुते, विज्ञाता यज्ञं करोति इत्यर्थः। इति कर्तृसामानाधिकरण्यनिर्देशात् बुद्धिव्यतिरिक्तस्यैव आत्मनः कर्तृत्वं सूच्यते इत्यदोषः। एवञ्च सूचनं लभ्यते, बुद्धिव्यतिरिक्तस्यैव कस्यचित् कर्तृत्वं सूच्यते। तत् कस्य भवितुमर्हति इत्युक्ते स्वप्नादिविहारसाधारण्येन कर्तृत्वं कस्यचित् एकस्य वक्तव्यं। स्वप्नादिविहारसाधारण्येन कर्तृत्वं तत् कस्य इति पृष्टे आत्मनः एव इति वक्तव्यम्। यतोहि स्वप्नदशायामपि अन्तःकरणस्य कर्तृत्वम् इति न, अन्तःकरणस्य करणत्वं वा तत्र विषयत्वं वा वक्तव्यम्। अन्तःकरणं विषयकोटौ प्रविष्टं, तर्हि स्वप्नविहारकर्तृत्वं तस्य वक्तुं न शक्यते, करणत्वस्य वा विषयत्वस्य वा वक्तव्यत्वात्। अतः तदपेक्षया अन्य एव कश्चित् कर्तृपदार्थः वक्तव्यः। स च जाग्रत् स्वप्न साधारण्येन यानि कर्माणि अस्माकं भवन्ति तादृशकर्मनिरूपितं कर्तृत्वं कस्य इति पृष्टे जीवस्य इति वक्तव्यम्। इह तु विज्ञानं यज्ञं तनुते इति कर्तृसामानाधिकरण्यनिर्देशात् बुद्धिव्यतिरिक्तस्यैव आत्मनः कर्तृत्वं सूच्यते इत्यदोषः। इतः परम् अग्रिमसूत्रस्य अवतारिका अत्राह। यदि बुद्धिव्यतिरिक्तो जीवः कर्ता स्यात्
सः स्वतन्त्रः सन् प्रियं हितं चैव आत्मनो नियमेन सम्पादयेत् न विपरीतं विपरीतमपि सम्पादयन् उपलभ्यते न च स्वतन्त्रम् अस्य आत्मनः ईदृशी प्रवृत्तिः अनियमेन उपपद्यते इति। अत्र अयं शङ्काभिप्रायः जीवस्य कर्तृत्वम् इत्युक्तं तर्हि स्वतन्त्रकर्ता इत्युक्तत्वात् स्वातन्त्र्यम् अवश्यं वक्तव्यं। जीवस्य यदि बुद्धिव्यतिरिक्तस्य जीवस्य कर्तृत्वं यदि उच्यते तर्हि स्वातन्त्र्यं स्यात्। अस्तु स्वातन्त्र्यम् इति चेत् इष्टापत्या परिहर्तुं न शक्यते। यदि जीवस्य स्वातन्त्र्यं कर्तृत्वान्यथानुपपत्या स्वातन्त्र्यं च उच्येत तर्हि सः स्वस्य प्रियं हितम् एव सम्पादयेत्, न तु अप्रियं न वा अहितं। परन्तु लोके तथा नास्ति। स्वस्य विपरीतमपि किञ्चित् जीवः करोति इति दृश्यते। तर्हि स्वस्य विपरीतं नैव कुर्यात् सः यदि स्वतन्त्रः स्यात्। न च स्वतन्त्रस्य आत्मनः ईदृशी प्रवृत्तिः अनियमेन उपपद्यते। अतः अत्र नियमेन स्वहितानुकूला एव प्रवृत्तिः जीवस्य इति वक्तुं न शक्यते इति कृत्वा कथं जीवस्य स्वतन्त्रत्वं कर्तृत्वं च इति शङ्का। अतः उत्तरं पठति उपलब्धिवदनियमः। यथा अयमात्मा उपलब्धिं प्रति स्वतन्त्रोऽपि अनियमेन इष्टमनिष्टं च उपलभते एवम् अनियमेनैव इष्टम् अनिष्टं च सम्पादयिष्यति इति। उपलब्धिवत् इति दृष्टान्तं दत्वा इमं प्रश्नं परिहरति। अयम् आत्मा उपलब्धिं प्रति स्वतन्त्रोऽपि साङ्ख्यं प्रति उच्यते। साङ्ख्यः उपलब्धिस्तु आत्मनः उपलब्धिं प्रति आत्मनः कर्तृत्वं मन्यते। उपलब्धिं प्रति आत्मनः एव कर्तृत्वम्, उपलब्ध्याश्रयत्वमेव कर्तृत्वं, तच्च आत्मनः एव इति साङ्ख्यमतं। तर्हि उपलब्धिं प्रति स्वतन्त्रोऽपि सः अनियमेन इष्टम् अनिष्टं च उपलभते खलु। अहम् उपलब्धिं प्रति स्वतन्त्रः, तर्हि इष्टमेव पश्यामि इति मया प्रतिज्ञा कर्तुं शक्यते वा? न शक्यते। तत्र अहम् अस्वतन्त्रः। इष्टम् अनिष्टं च पश्यामि, इष्टं च अनिष्टं च मया उपलभ्यते इति कृत्वा यथा उपलब्धिं प्रति कर्तृत्वम् इत्यस्य कः अर्थः? उपलब्ध्याश्रयत्वम् इत्यर्थः। तावदेव। तत्र कर्तृत्वे अङ्गीकृतेपि तच्च तत्र स्वातन्त्र्यं न दृश्यते। तद्वदेव क्रियां प्रति कर्तृत्वम् उच्यते चेदपि तत्र स्वातन्त्र्यं न भविष्यति। तावदेव। कृतिमत्वमेव कर्तृत्वं, तथापि कर्तृत्वमपि कृत्याश्रयत्वमेव, अन्यत् किमपि नास्ति। तत्रापि स्वातन्त्र्यं नास्ति। यथा उपलब्धौ स्वातन्त्र्यं नास्ति तथा किं कृत्याश्रयत्वेपि स्वातन्त्र्यं नास्ति इति। अनियमेनैव इष्टमनिष्टं च सम्पादयिष्यति। उपलब्धौ अपि अस्य स्वातन्त्र्यम् उपलब्धिहेतूपादानादिति चेत् न विषयप्रकल्पनामात्रप्रयोजनत्वाद् उपलब्धिहेतूनाम् उपलब्धौ तु अनन्यापेक्षत्वम् आत्मनः चैतन्ययोगात् इति। अत्र पृच्छति उपलब्धिं प्रति जीवस्य कर्तृत्वं नास्ति इति केन उक्तम्? उपलब्धिं प्रति कर्तृत्वम् अस्ति किल इति पूर्वपक्षी पृच्छति। यतोहि मया विषयविशेषः सम्पाद्यते। किमर्थम्? उपलब्ध्यर्थमेव। एतद् मम मास्तु, एतद् मम अस्तु इत्येवं स्वातन्त्र्येण हेतूपादानं विषयविशेषोपादानम् एवमेव करणानां प्रवर्तनम् एतत् सर्वं क्रियते। यदहं द्रष्टुमिच्छामि तत्प्रति अभिमुखी भवामि, चक्षुरिन्द्रियम् उद्घाटयामि। यद् द्रष्टुं नेच्छामि तत्र चक्षुषी निमीलयामि। एतत् सर्वं वर्तते। तर्हि उपलब्धौ स्वातन्त्र्यम् अस्ति किल इति चेत् न विषयप्रकल्पनामात्रप्रयोजनत्वाद् उपलब्धिहेतूनाम् इति। उपलब्धिहेतवः ये भवन्ति इन्द्रियादीनि, इन्द्रियादयः, ते किं कुर्वन्ति इत्युक्ते विषयप्रकल्पनां कुर्वन्ति। विषयविशेषसम्पादने एव तेषां स्वातन्त्र्यं, न तु उपलब्धौ। उपलब्धिस्तु स्वभावसिद्धा वर्तते। तस्याः उपलब्धेः विषयः अयं मा भूत् इत्येवं विषयविशेषनियमने कदाचित् इन्द्रियादीनां
इन्द्रियादिव्यापारे तत्रापि किं भवति इन्द्रियादिव्यापारे एव अस्माभिर्नियम्यते इन्द्रियव्यापारे जाते ततः परम् उपलब्धिस्तु वारयितुं केनापि न शक्यते यदि उपलब्धौ स्वातन्त्र्यं स्यात् तर्हि इन्द्रियादिव्यापार अनन्तरमपि उपलब्धिर्वारयितुं शक्येत परन्तु न शक्यते वारयितुं स्वयमेव जायते तद् अनिच्छतोपि विषयदर्शनं भवत्येव दर्शनं वा श्रवणं वा यत्किमपि भवत्येव उपलब्धौ तु अनन्यापेक्षत्वम् आत्मनः चैतन्ययोगात् यतः स्वप्रकाशचैतन्यसम्बन्धो जातश्चेत् तदवश्यं नाम प्रत्यक्षत्वाय यदपेक्ष्यते तद् जातं चेत् प्रत्यक्षं भवत्येव इति जातम् एवञ्च स्वातन्त्र्यमस्ति इत्यस्य अर्थः कः स्वतन्त्रकर्ता इति वर्तते स्वातन्त्र्यमस्ति इति कृत्वा यथा अस्माभिश्चिन्त्यते तथा स्वातन्त्र्यमस्ति इत्यर्थो न तत्र स्वातन्त्र्यं पारिभाषिकमेव तत्र स्वातन्त्र्यं विवक्षितं तत्तु अस्ति एव अपि च अर्थक्रियायामपि न अत्यन्तम् आत्मनः स्वातन्त्र्यमस्ति देशकालनिमित्तविशेषापेक्षत्वात् कस्यामपि अर्थक्रियायाम् अत्यन्तम् अतएव स्वतन्त्रत्वं कर्तृत्वम् उपपादयितुं स्वतन्त्रत्वं वक्तव्यं स्वतन्त्रत्वम् इत्यस्य यथाश्रुतार्थः यदि स्वीक्रियते भवता तर्हि कुत्रापि योजयितुं न शक्यते इति तदेव उच्यते अपि च अर्थक्रियायामपि न अत्यन्तम् आत्मनः स्वातन्त्र्यमस्ति देशकालनिमित्तविशेषापेक्षत्वात् एतत् सर्वम् अपेक्ष्य खलु भवति न च सहायापेक्षस्य कर्तुः कर्तृत्वं निवर्तते तत्र एतावता कर्तृत्वं न भवति इति न कुलालस्तु दण्डचक्रादीन् अपेक्षैव घटं करोति इत्येतावता कर्तृत्वं हीयते इति तु नास्ति तदवगन्तव्यं तत्र एतत् सर्वं कर्तृत्वस्य विरोधि नास्ति अत एव मया उक्तं कर्तृत्वं पारिभाषिकमेव इति न च सहायापेक्षस्य कर्तुः कर्तृत्वं निवर्तते भवति हि एधोदगाद्यपेक्षस्यापि पक्तुः पक्तृत्वम् एधांसि अपेक्ष्यन्ते उदगमपेक्ष्यते इत्येतावता पक्तृत्वं नास्ति इति न पाककर्तृत्वं भवत्येव सहकारी वैचित्र्याच्च इष्टानिष्टार्थक्रियायाम् अनियमेन प्रवृत्तिः आत्मनो न विरुध्यते इति तर्हि अनियमः कुतः इति पृष्टे सहकारी वैचित्र्यादिति सहकारी वैचित्र्यवशात् तत्र फले अनियमो जायते इति वक्तव्यं हितमिति मत्वा कृतं परन्तु अहितं जातम् इत्येतत् सर्वं लोके कुतः इत्युक्ते सहकारी वैषम्यात् कर्तृत्वं तु जातं परन्तु तत्र सहकारी वैलक्षण्यात् तत्र सहकारी इत्युक्ते यत्किमपि तत्र स्वीकर्तुं शक्यते वैलक्षण्यं जायते इति कृत्वा कर्तृत्वमेव नास्ति इति तु न शक्तिविपर्ययात् अन्तिमं सूत्रम् अन्तिमं सूत्रं न उपान्त्यं सूत्रम् इतश्च विज्ञानव्यतिरिक्तो जीवः कर्ता भवितुमर्हति यदि पुनः विज्ञानशब्दवाच्या बुद्धिरेव कर्त्री स्यात् ततः शक्तिविपर्ययः स्यात् इति सर्वत्र पञ्चमी आपत्तिपरा शक्तिविपर्ययात् शक्तिविपर्यय आपत्तेः इत्यर्थः बुद्धिरेव कर्त्री यदि स्यात् तर्हि शक्तिविपर्ययः स्यात् इति कुतः करणशक्तिर्बुद्धेर्हीयेत कर्तृशक्तिश्चापद्येत इति बुद्धेः करणशक्तिः प्रसिद्धा यतोहि अन्तःकरणं अन्तःकरणम् इति कुतः उच्यते अन्तःकरणस्य कल्पकं यत् प्रमाणं तेन प्रमाणेन यदा अन्तःकरणं सिद्ध्यति तदा करणत्वेनैव सिद्ध्यति इन्द्रियाणि किमर्थं कल्प्यन्ते इत्युक्ते करणम् अपेक्षते इति कृत्वैव या क्रिया सा कर्तुः करणसापेक्षा तर्हि किञ्चित् करणम् अपेक्षते करणेन भवितव्यम् इति करणत्वेन रूपेण इन्द्रियाणि सिद्ध्यन्ति अन्यथा इन्द्रियाणां कल्पनमेव मास्तु इन्द्रियमेव मास्तु इति पृष्टे तथा न पश्यति शृणोति इत्यादि क्रियायां करणापेक्षा वर्तते सकरणिका क्रिया चेत् सा सकरणिका इत्येवं कर्तुः करणापेक्षायां करणत्वेन रूपेण इन्द्रियाणि सिद्ध्यन्ति अन्तःकरणमपि तथैव
एवञ्च करणत्वेन रूपेण सिद्धानाम् एतेषां करणत्वं नास्ति इति वक्तुं न शक्यते। करणत्वं तु अस्ति इति अवश्यं वक्तव्यम्। यदि भवता पुनः कर्तृत्वम् उच्येत तर्हि करणत्वशक्तिः हीयेत, करणत्वशक्तिः न स्यात्। सत्याञ्च बुद्धेः कर्तृत्वशक्तौ तस्याः एव अहं प्रत्ययविषयत्वम् अभ्युपगन्तव्यम्। इदानीं भवान् यदि वदेत् भोः करणत्वशक्तिरस्तु तेन सह कर्तृत्वशक्तिरप्यस्तु इत्युच्यते चेत् करणत्वञ्च तस्याः कर्तृत्वञ्च तस्याः इति न वक्तव्यं। यतोहि यदि कर्तृत्वशक्तिरस्ति इत्युच्यते तत्र शक्तिद्वयं पृथगेव वक्तव्यम्, अन्यथा कारकभेदो न स्यात्। सापि शक्तिरस्तु इयमपि शक्तिरस्तु इति न वक्तव्यम्। एकस्यां विवक्षायाम् एकमेव, कर्तृत्वविवक्षायां कर्तृत्वमेव, करणत्वविवक्षायां करणत्वमेव। तर्हि यदा कर्तृत्वशक्तिः तदा करणत्वशक्तिर्न वक्तव्या। तदा पूर्वपक्षी वदति अस्तु कर्तृत्वशक्तिरेव अस्तु तर्हि बुद्धेः करणत्वशक्तिर्मास्तु इति यदि उच्येत तर्हि बुद्धेरेव आत्मत्वम् अङ्गीकर्तव्यम्। आत्मत्वम् अङ्गीकर्तव्यं नाम अस्माकं तु एतावदेव, यस्य तु कर्तृत्वशक्तिः वर्तते तस्य आत्मत्वं वक्तव्यं। तत् कादाचित् कन्न स्थिरं वक्तव्यं। तदा तदा विपरिवर्तमानम् इति न, स्थिरम् एकस्य कर्तृत्वं वक्तव्यमेव। अन्यत्र सर्वत्र यथा कथञ्चित् विवक्षामात्रं। मुख्यं कर्तृत्वं कस्य इति पृष्टे तत्र वैयाकरणाः वदन्ति विवक्षातः कारकाणि भवन्ति, सर्वस्यापि स्वस्वव्यापारं प्रति सर्वेषां करणानामपि कर्तृत्वमपि अस्ति इति वदन्ति। स्थाली पचति इत्यादि व्यवहारः अत एव उपपादनीयाः। स्थाल्याः अपि स्वनिष्ठक्रियां प्रति कर्तृत्वस्य सत्त्वात् स्थाली पचति इति व्यवहारः। एवं अस्ति खलु, एधांसि पचन्ति इति तत्र उपचारः इत्यपि नापेक्षते इति वदन्ति। यतः मुख्यमेव कर्तृत्वमस्ति। तत्र उपचारपदं न तु गौणार्थकं विवक्षापरमित्युक्तं तदेव, गौणम् इति न। यतोहि वैयाकरणानां मर्यादया तथा उक्तं। वैयाकरणमर्यादामनुसृत्य तत्र वक्तव्यं चेत् तत्र स्थाल्यां यः एधसां यः व्यापारः तद् व्यापाराश्रयत्वं कर्तृत्वं, धात्वर्थक्रियाश्रयत्वं कर्तृत्वम् इत्यादाय एतत् सर्वं वदन्ति। तच्च पारिभाषिकम्। इदानीं तु अस्माभिरुच्यमानं तन्न। स्थिरम् एकस्य स्थिरतया एकस्य कर्तृत्वं वक्तव्यं। तत् कस्य इति पृष्टे एकस्यैव वक्तव्यं। तद् यदि बुद्धेः इत्युच्यते तर्हि बुद्धेरेव आत्मत्वं वक्तव्यमित्येव आयातम्। यस्य तु स्थिरं कर्तृत्वं वक्तव्यं, स्थिरतया नियतं कर्तृत्वं वक्तव्यं, स पदार्थः आत्मा इत्येव। तत् बुद्धिः इति शब्देन उच्यते च शब्दभेदमात्रं, पदार्थस्तु स एव इति भविष्यति इति उक्तम्। इदानीं सत्याञ्च बुद्धेः कर्तृत्वशक्तौ तस्याः एव अहं प्रत्ययविषयत्वम् अभ्युपगन्तव्यं। बुद्धिरेव अहं प्रत्ययविषयः इत्यपि स्वीकर्तव्यम्। अहङ्कारपूर्विकायाः एव प्रवृत्तेः सर्वत्र दर्शनात् इति। किमर्थमिदमुच्यते इत्युक्ते अहं प्रत्ययविषयत्वम् अन्यस्य कर्तृत्वम् अन्यस्य इति तु अत्यन्तम् असङ्गतम्। अत्रैव अस्माकं अत्यन्तं विरोधः भवन्मते। अहङ्कारस्तु अहङ्कारविषयस्य आत्मत्वं बुद्धेश्च कर्तृत्वम् इति असङ्गतम् इति। अहङ्कारस्य यो विषयः, अहम् इत्यनुभवस्य यो विषयः तस्य कर्तृत्वं वक्तव्यम् इत्यत्रैव तात्पर्यं। तावदेव। उभयमपि बुद्धेः इत्युच्यते चेत् बुद्धेरेव अस्तु, भवतु नाम इति तावदेव। अहङ्कारपूर्विकायाः एव प्रवृत्तेः सर्वत्र दर्शनात् अहं गच्छामि, अहम् आगच्छामि, अहं भुञ्जे, अहं पिबामि इति च। तर्हि बुद्धौ एव उभयमानीय बुद्धेरेव कर्तृत्वं वदिष्यामि इति सः इष्टापत्या परिहरति। इदानीं कः विवादः तेन सह इति चेत् तथा न। तर्हि करणत्वं कस्य इति त्वया वक्तव्यं। यदि बुद्धिशब्देन उच्यमानः पदार्थ एव अहं प्रत्ययस्यापि विषयः, कर्तापि स एव इत्यस्तु, आत्मनः उभयमपि मास्तु, अहं प्रत्ययविषयत्वम् अपि आत्मनः नास्ति, बुद्धेरेव, कर्तृत्वमपि तस्याः एव इति यदि उच्यते,
इष्टापत्तिः इति यदि उच्यते तर्हि सः तं प्रति वक्तव्यं करणत्वं तर्हि कस्य इति प्रष्टव्यं। बुद्धेरेव कर्तृत्वम् अहं प्रत्ययविषयत्वं च आगतं, करणत्वं तर्हि कस्य? करणान्तरकल्पने गौरवम् इति कृत्वा किं कर्तव्यं तर्हि बुद्धेः करणत्वमेव इति स्वीकृत्य अहं प्रत्ययविषयत्वं कर्तृत्वम् इत्येतद्वयम् आत्मनः इत्युच्यते, तदा क्लेशो नास्ति। तत्र पुनः मया पूर्वोक्तं स्मार्यते, कर्तृत्वम् इत्यस्मिन् पदार्थे प्रविष्टा या कृतिः सा अन्तःकरणस्य परिणामः अन्तःकरणे एव अस्ति। तथापि अस्माभिः अनुभूयमानं वा लोकव्यवहारे व्यवह्रियमाणं वा शास्त्रेण व्यवह्रियमाणं वा कर्तृत्वम् आत्मनः कर्तृत्वमेव इति इदमेव वक्तव्यम्। आत्मनि यद्यपि आरोपितमेव तत्, परन्तु आरोपितमपि आदाय आत्मनः एव कर्तृत्वं व्यपदिश्यते। लोकेपि तथैव, अहं प्रत्ययविषयत्वमपि तथैव। अन्तःकरणविशिष्टस्य आत्मनः इत्युच्यते, विरोधो नास्ति, परन्तु आत्मनि आनेतव्यम् इत्यत्रैव तात्पर्यम्। अहङ्कारपूर्विकायाः एव प्रवृत्तेः सर्वत्र दर्शनात् अहं गच्छामि, अहम् आगच्छामि, अहं भुञ्जे, अहं पिबामि इति च तस्याः कर्तृत्वशक्तियुक्तायाः सर्वार्थकारिण्याः सर्वार्थकारी करणम् अन्यत् कल्पयितव्यम् इति। तस्याः कर्तृत्वशक्तियुक्तायाः सा यदि बुद्धिः कर्त्री इत्युच्यते तर्हि तस्याः बुद्धेः कृते करणम् अन्यत् कल्पयितव्यं स्यात्। सर्वार्थकारिण्याः सर्वार्थकारी करणम् अन्यत् कल्पयितव्यं स्यात्। बुद्धिः स्वयं सर्वार्थकारिणी, पुरुषस्य कृते सर्वार्थकारिणी बुद्धिः इति भवता उक्तं, भवतां सिद्धान्तः साङ्ख्यानाम्। इदानीं सा पुरुषस्य कृते सर्वार्थकारिणी इत्यस्य अर्थः कः? सर्वार्थकर्त्री इत्यर्थः। कर्तृत्वं स्वीकृतम्। अहं प्रत्ययविषयत्वमपि अन्तःकरणस्यैव, कर्तृत्वमपि तस्यैव इति साङ्ख्यानां मतं। पुरुषस्य कृते सर्वार्थकारिणी सा, सर्वार्थकर्त्री इत्यर्थः। तर्हि तस्याः करणं किम् इत्यपेक्षायाम् अन्यत् कल्पयितव्यं। तच्च त्वया कल्प्यमानं न दृश्यते। इन्द्रियाणि सन्ति, परन्तु मनस्थाने अन्यत् किञ्चित् अपेक्षते। तत् किम् इत्युक्ते उत्तरं नास्ति, इदम् असङ्गतम् इति। सर्वार्थकारिकरणम् अन्यत् कल्पयितव्यं। शक्तोऽपि हि सन् कर्ता करणम् उपादाय क्रियासु प्रवर्तमानो दृश्यते इति। शक्तोऽपि सन्, शक्तः अस्मि इति कृत्वा करणं विना कर्तुं शक्नोमि वा? न शक्यते। करणम् उपादाय एव प्रवर्तमानो दृश्यते। अस्माभिः किमुच्यते इत्युक्ते आत्मा कर्ता स्वकीयं करणं मनः आदाय चिन्तयति, सङ्कल्पविकल्पान् करोति, निश्चयं करोति, मननं करोति, श्रवणं करोति, सर्वं करोति। कः? आत्मा। करणं किं? बुद्धिः इति। तव मते श्रवणं मननं सर्वस्यापि कर्ता कर्त्री बुद्धिश्चेत् करणं किमिति वक्तव्यम्? अन्यस्य कल्पने कल्पनागौरवं भवति, अनवस्था च भविष्यति। तुल्यन्यायेन तत्रापि प्रष्टव्यत्वात् इति। ततश्च संज्ञामात्रे विवादः स्यात् न वस्तुभेदः कश्चित् इति। यदि भवता बुद्धेरपि किञ्चित् करणान्तरं प्रकल्प्य तत्रैव अवस्थापयति तर्हि संज्ञाभेदः एव स्यात्। अस्माभिः आत्मा इति उच्यते, तत्स्थाने त्वया बुद्धिः इति उच्यते इति शब्दमात्रे विवादः स्यात्, वस्तुभेदो न भवति इति। करणव्यतिरिक्तस्य कर्तृत्वाभ्युपगमात्, यतः करणव्यतिरिक्तं किञ्चित् कश्चित् कर्ता स्वीकृतः, करणमन्यत् कल्पितं, तद्व्यतिरिक्तः व्यतिरिक्ता बुद्धिः कर्त्री इति स्वीकृतम् इति कृत्वा शब्दमात्रे विवादः स्यात्। अन्तिमं सूत्रं समाध्यभावाच्च योप्ययम् औपनिषदात्मप्रतिपत्तिप्रयोजनः समाधिः उपदिष्टः वेदान्तेषु। औपनिषदात्मप्रतिपत्तिप्रयोजनः, औपनिषदम् आत्मतत्त्वम्, औपनिषदः यः आत्मा, औपनिषदात्मा, औपनिषत् इति पदं न, औपनिषदः यः आत्मा, औपनिषदश्चासौ आत्मा च औपनिषदात्मा, तस्य प्रतिपत्तिः औपनिषदात्मप्रतिपत्तिः प्रयोजनं यस्य समाधेः, सः समाधिः उपदिष्टः वेदान्तेषु
आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निधिध्यासितव्यः सोऽन्वेष्टव्यस्य विजिज्ञासितव्यः ओम् इत्येवं ध्यायथ आत्मानम् इत्येवं लक्षणः समाधिः अत्र समाधिशब्दप्रयुक्तः भाष्यकारैः एकाग्रता इत्यर्थे अथवा निधिध्यासनं समाध्यर्थम् इदं सर्वम् उपदिष्टम् इति वा अपेक्षते चित्तस्य आधानं सम्यक् आधानं समाधिः इति अत्र निधिध्यासनम् इत्येव न श्रवणमपि समाधिरेव इति श्रवणमपि समाधिः मननमपि समाधिः तत्र एकाग्रतया तत्त्वनिर्णयः क्रियते खलु एकाग्रतां विना भवति वा न भवति अतः श्रवणसम्बन्धिनी या एकाग्रता तामादाय श्रवणं समाधिः इत्युक्तं मननं समाधिः निधिध्यासनं समाधिः इति समाधिशब्दः अवयवार्थम् आदाय प्रयुक्तः भाष्यकारैः समाधिः उपदिष्टः वेदान्तेषु कः सः आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निधिध्यासितव्यः सोऽन्वेष्टव्यस्य विज्ञासितव्यः ओम् इत्येवं ध्यायथ आत्मानम् एवञ्च श्रवणं वा मननं वा निधिध्यासनं वा भवतु एतत् सर्वम् उक्तरीत्या समाधिविशेषः तस्य कर्ता कः इत्युक्ते जीवः इति वक्तव्यम् इत्येवं लक्षणः सोऽपि असति आत्मनः कर्तृत्वेनोपपद्येत एवञ्च केवलं कर्मशास्त्र अन्यथानुपपत्त्या इत्येव न कर्मशास्त्रे यजेतस्वर्गकामः इति विधानं वर्तते तावन्मात्रं न मोक्षशास्त्रेपि श्रवणमननादिकर्तृत्वम् आत्मनः उपदिश्यते आत्मा संस्कर्तव्यः तत्र आत्मनः संस्कारो नाम कीदृशः इति पृष्टे अन्तःकरणद्वारा एव वक्तव्यं नास्ति इति न परन्तु आरोपितमपि तत् कर्तृत्वम् आत्मनि वक्तव्यम् इत्येवं आत्मनः कर्तृत्वं विहाय विना एतत् सर्वं न सिद्ध्यति इति आत्मनः कर्तृत्वं वक्तव्यम् इति साङ्ख्यमतं निराकृत्य साङ्ख्यमते बुद्धेरेव कर्तृत्वम् इति मतमस्ति तन्निराकृत्य अत्र आत्मनः कर्तृत्वं व्यवस्थापितम् इति ओम नमः